अथ श्री बृहन्नारदीये महापुराणे पुरुषोत्तममासमाहात्म्ये श्री नारायण नारद संवादे प्रश्नविधिर्नाम द्वितीयोऽध्यायः। सूत उवाच राज्ञा पृष्टं शुकेनोक्तं श्रीमद्भागवतं परं शुकप्रसादात् तच्छ्रुत्वा दृष्ट्वा राज्ञो विमोक्षणम्। अत्राहमागतो विप्रान् सत्रोद्यमपरायणान् द्रष्टुकामः कृतार्थोऽहं जातो दीक्षितदर्शनात्। ऋषय ऊचुः साधो वार्तान्तरं त्यक्त्वा अपूर्वं यत्तु श्रुतं त्वया कृष्णद्वैपायनमुखाद् यच्छ्रुतं तद्वदस्व नः। सारात् सारतरां पुण्यां कथामात्मप्रसादनीं पाययस्व महाभाग सुधाधिकतरां परां। सूत उवाच विलोमजोऽपि धन्योऽस्मि यन्मां पृच्छत सत्तमाः यथा ज्ञानं प्रवक्ष्यामि यच्छ्रुतं व्यासवक्त्रतः। एकदा नारदो गच्छन् नरनारायणालयं तापसैर्बहुभिः सिद्धैर्देवैरपि निषेवितं बदर्यक्षामलैर्विल्वैराम्रैराम्रातकैरपि कपित्थैर्जम्बुनिपाद्यैर्वृक्षैरन्यैर्विराजितं। विष्णुपादोदकी पुण्या लक्नन्दास्ति यत्र च तत्र गत्वा नमद्देवं नारायणमहामुनिं। परब्रह्मणि संलग्न मानसं च जितेन्द्रियं जितारिषट्कममलं प्रस्फुरत् बहुलप्रभं। नमस्कृत्वा च साष्टाङ्गं देवदेवं तपस्विनं कृताञ्जलिपुटो भूत्वा तुष्टाव नारदो विभुम्। नारद उवाच देवदेव जगन्नाथ कृपाकूपार सत्पते सत्यव्रतस्त्रिसत्योऽसि सत्यात्मा सत्यसम्भवः। सत्ययोने नमस्तेस्तु त्वामहं शरणं गतः तपस्तेऽखिलशिक्षार्थं मर्यादास्थापनाय च। यथैकेन कृतात् पापात् कलौ मज्जति मेदिनी तथैवैककृतात् पुण्यात् तरतेयं न संशयः। कृतादिषु यथा पूर्वम् ईकरं तत्समस्तगं तादृक्स्थितिं निराकृत्य कलौ कर्तैव केवलं। लिप्यते पुण्यपापाभ्याम् इति ते तपसि स्थितिः भगवन् प्राणिनः सर्वे विषयासक्तमानसाः। दारापत्यगृहासक्तास्तेषां हितकरं च यत् ममापि हितकृतं किञ्चित् विचार्य वक्तुमर्हसि। त्वन्मुखात् श्रोतुकामोऽहं ब्रह्मलोकादिहागतः उपकारप्रियो विष्णुरिति वेदविनिष्ठितं। तस्माल्लोकोपकाराय कथासारं वदाधुना यस्य श्रवणमात्रेण निर्भयं विन्दते पदम्। नारदस्य वचः श्रुत्वा प्रहस्य भगवान् ऋषिः कथां कथितुमारेभिः पुण्यां भुवनपावनीम्। श्रीनारायण उवाच गोपाङ्गना वदनपङ्कजषट्वदस्य रासेश्वरस्य रसिकाभरणस्य पुंसः वृन्दावने विहरतो ब्रजभर्तुरादेः पुण्यां कथां भगवतः शृणु नारद त्वम्। चक्षुर्निमेषपततो जगतां विधाता तत्कर्मवत्स कथितुं भुवि कः समर्थः। त्वञ्चापि नारदमुने भगवच्चरित्रं जानासि सारसरसं
वचसामगम्यं तथापि वक्षे पुरुषोत्तमस्य माहात्म्यमत्यद्भुतमादरेण दारिद्र्यवैधव्यहरं यशस्यं सत्पुत्रदं मोक्षदमाशु सेव्यं। नारद उवाच पुरुषोत्तमस्तु को देवो माहात्म्यं तस्य किं मुने अत्यद्भुतमिवा भाति विस्तरेण वदस्व मे। सूत उवाच नारदोक्तं वचः श्रुत्वा मुनिर्नारायणो ब्रवीत् समाधाय मनः सम्यक् मुहूर्तं पुरुषोत्तमे। श्रीनारायण उवाच पुरुषोत्तमेति मासस्य नामाप्यस्ति सहेतुकं तस्य स्वामी कृपासिन्धुः पुरुषोत्तम उच्यते। ऋषिभिः प्रोच्यते तस्मान् मासः श्रीपुरुषोत्तमः तस्य व्रतविधानेन प्रीतः स्यात् पुरुषोत्तमः। नारद उवाच सन्ति मध्वादयो मासाः सेश्वरास्ते श्रुतामजं तन्मध्ये न श्रुतो मासः पुरुषोत्तमसंज्ञकः। पुरुषोत्तमस्तु को मासः तस्य स्वामी कृपानिधिः पुरुषोत्तमः कथं जातः तन्मे ब्रूहि कृपानिधे। स्वरूपं तस्य मासस्य सविधानं वद प्रभो किं कर्तव्यं कथं स्नानं किं दानं तत्र सत्पते। जपपूजोपवासादि साधनं किञ्च भण्यतां तुष्येत् कृतेन को देवः किं फलं वा प्रयच्छति। एतदन्यच्च यत्किञ्चित् तत्त्वं ब्रूहि तपोधन अनापृष्टमपि ब्रूयुः साधवो दीनवत्सलाः। नरा ये भुवि जायन्ते परभाग्यानुवर्तिनः दारिद्र्यपीडिता नित्यं रोगिणः पुत्रकाङ्क्षिणः। जडामूकादाम्भिकाश्च हीनविद्याः कुचैलिनः नास्तिका लम्पटानी च जर्जराः परसेविनः। नष्टाशा भग्नसङ्कल्पाः क्षीणतत्त्वाः कुरूपिणः रोगिणः कुष्ठिनो व्यङ्गा नेत्रहीनाश्च केचन। इष्टमित्रकलत्राप्त पितृमातृवियोगिनः शोकदुःखादिशुष्काङ्गा स्वेष्टवस्तुविवर्जिताः। पुनर्नैवं विधास्ते स्युर्यत्कृतेन श्रुतेन च पठितेनानुचीर्णेन तद्वदस्व मम प्रभु। वैधव्यं वन्ध्यता दोषं हीनाङ्गत्वदुराधयः रक्तपित्ताद्यपस्मार राजयक्ष्मादयश्च ये। एतैर्दोषसमूहैश्च दुःखितान् वीक्षमानवान् दुःखितोऽस्मि जगन्नाथ कृपां कृत्वा ममोपरि। विस्तरेण वद ब्रह्मन् मन्मनो मोदहेतुकं सर्वज्ञः सर्वतत्त्वानां निधानं त्वमसि प्रभु। सूत उवाच इति विधितनयोदितं रसालं जनहितहेतुनिशम्य देवदेव अभिनवघनरावरम्य वाचा वददभिभूज्य मुनिं सुधांशु शान्तम्। इति श्री बृहन्नारदीये पुराणे पुरुषोत्तममासमाहात्म्ये श्रीनारायण नारद संवादे प्रश्नविधिर्नाम द्वितीयोऽध्यायः। श्री पुरुषोत्तमार्पणमस्तु।